ऋषभ रेडियो, જેમાં છે જૈન ધાર્મિક ગીતોનો અનમોલ ખજાનો, એ પણ એડ્સ ફ્રી. તો આજે જ વસાવો અને સ્વજનોને ભેટ આપો. સ્મરણ 8 શ્રી કલ્યાણ મંદિર સ્તોત્ર. શ્રી કલ્યાણ મંદિર સ્તોત્ર પરમ પૂજ્ય આચાર્ય શ્રી સિદ્ધસેન દિવાકર સૂરીએ રચેલું છે. આ સ્તોત્રની વાર્તા પ્રમાણે મહાકાળના મંદિરમાં શિવલિંગ સમક્ષ આ સ્તોત્રની રચના થઈ હતી અને શિવલિંગમાંથી જ પાર્શ્વનાથ ભગવાનની તેજસ્વી પ્રતિમા પ્રગટ થઈ હતી. આ સ્થાન અને આ પ્રતિમા આજે પણ માલવાના ઉજ્જૈનમાં વિદ્યમાન છે. કલ્યાણ મંદિર મુદાર ભવાદ્ય ભેદી ભીતા ભયા પ્રદમનિંદિત માઘ્રિપાત્મં સંસાર સાગર નિમજ્જદશે સૃજન્તુ પોતાયમાનમભિનામ્ય જીનેશ્વરસ્ય યસ્ય સ્વયં સુરગુરુર્ગરિમાંબુરાશે સ્તોત્રં સુવિસ્તૃતમતીર્ણ વિભુર્વિધાતું તીર્થેશ્વરસ્ય કમઠા સ્મયધૂમકેતો તસ્યાહમેશ કિલ સંસ્તવनं કરિષ્યે સામાન્યતોऽપि તવ વર્ણયિતું સ્વરૂપા મસ્માદૃશા કથમધીશ ભવન્ત્યધીશા દૃષ્ટોऽપि કૌશિક શિશુર્યદિ વા દિવાંધો રૂપં પ્રરૂપયતિ કિં કિલ ઘર્મરશ્મિ મોહક્ષયાદનુભવન્નપિ નાથમર્ત્યો નૂनं ગુણાन् ગણયિતું ન તવ ક્ષમિતા કલ્પાन्तवान्तपयसा प्रकटोऽपि अस्मान् मीयेत केन जलधेर्ननुरत्नराशि अभ्युद्यतोऽस्मि तव नाथ जडांशयोऽपि कर्तुं स्तवं लसदसंख्यगुणाकरस्य बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वधियाम्बुराशे ये योगिनामपि न यान्ति गुणांस्तवेश वक्तुं कथं भवति तेषु ममावकाश जाता तदेवमसमीक्षितकारितेयं जल्पन्ति वा निजगिरा ननु पक्षिणोऽपि आस्तामचिन्त्य महिमाजिनसंस्तवास्ते नामापि पाति भवतो भवतो जगन्ति तीव्रात् पोपहत पान्थ जनान् निदाघे प्रीणाति पद्मसरसा सरसो निलोपि रुद्वर्तिनी त्वयि विभो शिथिली भवन्ति जन्तो क्षणेन निबिडा अपि कर्मबन्धा सद्यो भुजङ्गममया इव मध्यभाग मभ्यागते वनशिखण्डिनि चन्दनस्य
मुच्यन्त एव मनुजा सहसा जिनेन्द्र रौद्रैरुपाद्रवशतैस्त्वयि वीक्षितेऽपि गोस्वामिनी स्फुरित तेजसि दृष्टमात्रे चौरैरिवाशु पशवा प्रपलायमाने त्वं तारको जिन कथं भविनान्त एव त्वामुद्वहन्ति हृदयेन यदुत्तरन्त यद्वा धृतिस्तरति जलमेशनून मन्तर्गतस्य मरुता स किलानुभावा यस्मिन् हर प्रभृतयोऽपि हता प्रभावा सोऽपि त्वया रतिपति क्षपितः क्षणेन विद्यापिता हुतभुजा पायसार्थेन पीतं न किं तदपि दूर्धरवाडवेन स्वामिन्नल्पगरिमाणमपि प्रपन्ना स्त्वां जन्तव कथमहो हृदये दधाना जन्मोदधिं लघुतरन्त्यतिलाघवेन चिन्त्यो न हन्त महतां यदि वा प्रभावा क्रोधस्त्वया यदि विभो प्रथमं निरास्तो ध्वस्तास्तदा बत कथं किल कर्मचौरा प्लोषत्यमूत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि त्वां योगिनो जिन सदा परमात्मरूप मन्वेषयन्ति हृदयाम्बुजकोशदेशे पूतस्य निर्मलरुचेर्यदि वा किमन्य दक्षस्य सम्भवि पदं ननु कर्णिकाया ध्यानाजिनेश भवतो भविनः क्षणेन देहं विहाय परमात्मदृशां व्रजन्ति तीव्रानलादुपलभावमपास्य लोके चामीकरत्वमचिरादिवधातु भेदा अन्तः सदैव जिनयास्य विभाव्यसे त्वं भव्यः कथं तदपि नाशयसे शरीरम् एतत् स्वरूपमथ माध्यविवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावा आत्मा मनीषिभिरयं त्वद्भेदबुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभावा पानीयमप्यमृतमेत्यनुचिन्त्यमानम् किं नामनो विषविकारमपाकरोति त्वामेव विततमसम्पर्वादिनोऽपि नूनं विभो हरिहरा दिधिया प्रपन्ना
नो गृह्यते विविधवर्णविपर्ययेण धर्मोपदेशसमये सविधानुभावा दास्तां जनो भवति ते तरुराप्यशोक अभ्युद्गते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोक चित्रं विभो कथम वाङ्मुखवृन्तमेव विश्वपतत्यविरला सुरपुष्पवृष्टि त्वद्गोचरेषु मनसां यदि वा मुनीश गच्छन्ति नूनमध एव हि बन्धनानि स्थाने गभीरहृदयो दधि सम्भवाय पीयूषतां तव गिरा समुदीरयन्ति पीत्वा यतः परमसम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्यजरामरत्वम् स्वामिन् सुदूरमवनम्य समुत्पतन्तो मन्ये वदन्ति शुचयः सुरचामरौघा येऽस्मै नतिं विदधते मुनिपुङ्गवाय ते नूनमूर्ध्वगतया खलु शुद्धभावा श्यामं गभीरगिरमुज्ज्वलहेमरत्न सिंहासनस्थमिह काव्यशिखण्डिनस्त्वम् आलोकयन्ति रभसेन नदन्तमूचै चामीकराद्रिशिरसि वनमाम्बुहाहम् उद्गच्छता तव शिति द्युतिमण्डलेन लुप्तच्छदच्छ विरशोकतरुर्बभूव सान्निध्यतोऽपि यदि वा तव वीतराग निरागतां व्रजति को न सचेतनोऽपि भो भो प्रमादमवधूय भजध्वमेन मागत्य निर्वृतिपुरीं प्रति सार्थवाहम् एतन्निवेदयति देव जगत्त्रयाय मन्येन दन्नभिनभ सुरदुन्दुभिस्ते उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विधुरयं विहताधिकार मुक्ताकलापकलितोच्छ्वसितात्पात्र व्याजात्रिधा द्रुततनुर्ध्रुवमभ्युपेत स्वेन प्रपूरितजगत्त्रयपिण्डितेन कान्तिप्रतापयशसामिव सञ्चयेन माणिक्यहेमरजत प्रविनिर्मितेन सालत्रयेण भगवन्नभितो विभासि दिव्यस्त्रजोजिन
जन्मत्रिदशाधिपाना मुत्सृज्य रत्नरचितानपि मौलिबन्धान् पादौ श्रयन्ति भवतो यदि वा परत्र त्वत्सङ्गमे सुमनसो न रमन्त एव त्वं नाथ जन्म जलधिर्विपराङ्मुखोऽपि यत्तारयस्य सुमतो निजपृष्ठलग्नान् युक्तं हि पार्थिवनिपास्य सतस्त्ववैव चित्रं विभो यदसि कर्म विपाकशून्य विश्वेश्वरोऽपि जनपालक दुर्गतस्त्वं किं वाक्षर प्रकृतिरप्यलिपिस्त्वमीश अज्ञानवत्यपि सदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतु प्राग्भारसंवृतनभांसि रजांसि रोषा दुत्थापितानि कमठेन शठेन यानि छायापितैस्तवननाथ हता हताशो ग्रस्तस्त्वमीभिरयवेव परं दुरात्मा यद्गर्जदूर्जितघनौघमदभ्रभीमं पश्यत्तडिन्मुसलमांसलघोरधारं दैत्येन मुक्तमथ दुस्तरवारिदाद्रे तेनैव तस्य जिनदुस्तरवारिकृत्यम् त्वस्तोर्ध्वकेश विकृताकृतिमर्त्यमुण्ड प्रालम्बभृद्भयदवाक्त्रविनीर्यदग्नि प्रेतव्रज प्रतिभवन्तमपीरितोय सोऽस्याभवत् प्रतिभवं भवदुःखहेतु धन्यास्त एव भुवनाधिपये त्रिसंज्ञा माराधयन्ति विधिवद्विधुतान्यकृत्या भक्त्युल्लसत्पुलकपक्ष्मलदेहदेशा पादद्वयं तव विभो भुवि जन्म भाज अस्मिन्नपार भववारिनिधौ मुनीश मन्येन मे श्रवणगोचरतां गतोऽसि आकर्णिते तु तव गोत्रपवित्रमन्त्रे किं वा विपद्विषधरि सविधं समेति जन्मान्तरेऽपि तव पादयुगं न देव मन्ये मया महितमीहितदानदक्षं तेनेह जन्मनि मुनीश परा भवानं जातो निकेतनमहं मथिताशयानां नूनं न मोहतिमिरा वृतलोचनेन पूर्वं विभो सकृदपि
मर्माविधो विधुरयन्ति हि मामनर्था प्रोद्यत्प्रबन्धगतयः कथमन्यथैते आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या जातोऽस्मि तेन जनबान्धवदुःखपात्रम् यस्मत्क्रिया प्रतिफलन्ति न भावशून्या त्वं नाथ दुःखी जनवत्सल हे शरण्य कारुण्यपुण्यवसते वशिनां वरेण्य भक्त्या न ते मयि महेश दयां विधाय दुःखाङ्कुरोद्दलनतत्परतां विधेहि निसंख्यसार शरणं शरणं शरण्य मासाद्य सादितरिपु प्रथितावदातम् त्वत्पादपङ्कजमपि प्रणिधानवन्ध्यो वध्योऽस्मि चेद्भुवन पावनः हतोऽस्मि देवेन्द्रवन्द्यविदिता किल वस्तुसार संसारतारक विभो भुवनाधिनाथ त्रायस्व देव करुणा रुदमा पुनीः सीदन्तमद्य भयदा व्यसनाम्बुराशे यद्यस्ति नाथ भवदङ्घ्रिसरोरुहाणम् भक्तेः फलं किमपि सन्तति सञ्चिताया तन्मे त्वदेक शरणस्य शरण्यभूया स्वामी त्वमेव भुवने भवान्तरेऽपि इत्थं समाहितधियो विधिवजिनेन्द्र सान्द्रोल्लसत्पुलककञ्चुकिताङ्गभागा त्वद्बिम्बनिर्मलमुखाम्बुजबद्धलक्षा ये संस्तवं तव विभो रचयन्ति भव्या जननयन कुमुदचन्द्र प्रभास्वरा स्वर्गसम्पदो भुक्त्वा ते विगलितमलनीचया अचिरान्मोक्षं प्रपाद्यन्ते